वामेन स्वर्णपात्रीम् अनुपमपरमान्नेन पूर्णां दधानाम् अन्येन स्वर्णदर्वीन् निजजनहृदयाभीष्टदान् धारयन्तीम् सिन्दूरारक्तवस्त्रां विविधमणिलसद्भूषणां मेचकाङ्गीम् तिष्ठन्तीमग्रतस्ते मधुमदमुदितामन्नपूर्णान्नमामि पङ्क्त्योपविष्टान् परितस्तु चक्रं शक्त्या स्वया लिङ्गितवामभागान् सर्वोपचारैः परिपूज्य भक्त्या तवाम्बिके पारिषदान्नमामि परमामृतमत्तसुन्दरी गणमध्यस्थितमर्कभासुरम् परमामृतघूर्णिते क्षणं किमपि ज्योतिरुपास्महे परम् दृश्यते तव मुखाम्बुजं शिवे श्रूयते स्फुटमनाहतध्वनिः अर्चने तव गिरामगोचरे न प्रयाति विषयान्तरं मनः त्वन्मुखाम्बुजविलोकनोल्लसत्प्रेमनिश्चलविलोचनद्वयीम् उन्मनीमुपगतां सभामिमां भावयामि परमेशि तावकीम् चक्षुः पश्यतु नेह किञ्चन परं घ्राणन्न वा जिघ्रतु श्रोत्रं हन्त शृणोतु न त्वगपि न स्पर्शं समालम्बताम् जिह्वा वेत्तु न वारसं मम परं युष्मत्स्वरूपामृते नित्यानन्दविघूर्णमाननयने नित्यं मनोमज्जतु यस्त्वां पश्यति पार्वती प्रतिदिनं ध्यानेन तेजोमयीम् मन्ये सुन्दरि तत्त्वमेतदखिलं वेदेषु निष्ठाङ्गतम् यस्तस्मिन् समये तवार्चनविधावानन्दसान्द्राशयः यातोऽहं तदभिन्नतां परशिवे सोऽयं प्रसादस्तव गणाधिनाथं वटुकं च योगिनीः क्षेत्राधिनाथं च विदिक्चतुष्टये सर्वोपचारैः परिपूज्य भक्तितः निवेदयामो बलिमुक्तयुक्तिभिः वीणामुपान्ते खलु वादयन्त्यै निवेद्य शेषं खलु शेषिकायै सौवर्णभृङ्गारविनिर्गतेन जलेन शुद्धा चमनं विधेहि ताम्बूलं विनिवेदयामि विलसत्कर्पूरकस्तूरिका जातीपूगलवङ्गचूर्णखदिरैः भक्त्या समुल्लासितं स्फूर्जद्रत्नसमुद्गकप्रणिहितं सौवर्णपात्रे स्थितैः दीपैरुज्ज्वलमन्नचूर्णरचितैः आरार्तिकं गृह्यताम्।